एतावत्पर्यन्तं वयं पठितवन्तः प्रायः। पंडिताः कवयः शूराः कलावन्तस्तपस्विनः वैद्यस्येव सवित्तस्य वीक्षन्ते मुखमातुराः इति एतावत्पर्यन्तं तस्य पत्नी, तस्य कदरीयस्य, तस्य कृपणस्य पत्नी न कृपणस्य पत्नी न कृपणः एतावत् वदति। इदानीं कृपणः तस्य पत्नीम् एतानि वचनानि वदति। एतानि वचनानि श्रुत्वा तस्य पत्नी तं किं वदति इति अग्रे उच्यते। इति तस्य वचः श्रुत्वा अहं मङ्गलश्लोकं न उक्तवान्। अस्तु, मङ्गलश्लोकम् उक्त्वा अनुवर्तनं करोमि। प्रशान्ताशेषविघ्नाय दर्पसर्पापसर्पणात् सत्यामृतनिधानाय स्वप्रकाशविकासिने संसारव्यतिरेकाय हृतोत्सेकाय चेतसः प्रशमामृतसेकाय विवेकाय नमो नमः। इदानीं तस्य पत्नी वक्तुम् आरम्भं करोति। इति तस्य वचः श्रुत्वा कृपणस्यार्थनिष्कृपम् सातमूचे समुचितं सत्त्वस्याभिजनस्य च। इति तस्य वचः श्रुत्वा, एतावत्पर्यन्तं सः कृपणः यानि वचांसि उक्तवान् तानि वचांसि श्रुत्वा, तानि वचनानि श्रुत्वा कस्य कृपणस्य कृपणस्य तानि वचनानि श्रुत्वा अथवा कृपणस्य तद्वचः श्रुत्वा, कीदृशं तद्वचः इति चेत् अर्थनिष्कृपं वचः, अर्थकारणेन कृपारहितम् आसीत् तद्वचः। अर्थकारणेन इत्युक्ते अर्थलोभेन, धनलोभेन तस्य वचः निष्कृपम् आसीत्, कृपारहितम् आसीत्। निर्गता कृपा यस्मात् तत् निष्कृपं वचः। तादृशं वचः श्रुत्वा सा तम् ऊचे, ऊचे इत्युक्ते उक्तवती इति लिट्लकारे। सा तमूचे समुचितं सत्त्वस्य अभिजनस्य च, सत्त्वस्य अभिजनस्य च समुचितं सा ऊचे, सा उक्तवती। सत्त्वस्य इत्युक्ते तस्याः सत्त्वगुणः यः अस्ति तस्य समुचितम् इत्युक्ते तस्याः सत्त्वगुणानुगुणं तस्याः सत्त्वगुणस्य योग्यं वचः, तथैव तस्याः अभिजनस्य योग्यं वचः। अभिजनः इत्युक्ते अत्र वंशः, कुलम् इत्यर्थः। इत्युक्ते यस्मात् कुलात्, यस्मात् गृहात् सा आगतवती तस्य गृहस्य अथवा तस्य कुलस्य समुचितम् अनुगुणं वचः सा उक्तवती। इति तस्य वचः श्रुत्वा कृपणस्यार्थनिष्कृपं सातमूचे समुचितं सत्त्वस्याभिजनस्य च। सन्तः कुर्वन्ति यत्नेन धर्मस्यार्थे धनार्जनं धर्माचारविहीनानां द्रविणं मलसञ्चयः। सन्तः कुर्वन्ति यत्नेन धर्मस्यार्थे धनार्जनं। सन्तः इत्युक्ते सज्जनाः, सन्तः इति बहुवचनं, सन् सन्तौ सन्तः इति। सन्तः यत्नेन धनार्जनं कुर्वन्ति। किमर्थं? धर्मस्यार्थे। धर्मस्यार्थे इत्युक्ते धर्मस्य कृते इति। तत्र अर्थे इति एतत् अव्ययम्, अव्ययरूपेण प्रयुज्यते अर्थे इति। यथा कृते इति वयं वदामः, धर्मस्य कृते, तस्मिन्नेव अर्थे धर्मस्य अर्थे इति। अर्थे इति तत्र सप्तम्यन्तं रूपम् इति न, तद् अव्ययरूपेण कृते इतिवत्। पुत्रस्य कृते अथवा शिक्षणस्य कृते, गृहस्य कृते इति वयं यथा वदामः तथैव गृहस्य अर्थे, पुत्रस्य अर्थे एवमपि प्रयोगः भवितुमर्हति। अर्थे कृते इति समानार्थे। एवञ्च धर्मस्यार्थे इत्युक्ते धर्मनिमित्तं सन्तः यत्नेन धनार्जनं कुर्वन्ति। धर्माचारविहीनानां द्रविणं मलसञ्चयः। ये धर्माचारविहीनाः, ये धर्माचारं न पालयन्ति तेषां कृते द्रविणम् इति एतत् मलसञ्चयः इव। मलस्य सञ्चयः इत्युक्ते मालिन्यस्य सञ्चयः, मलिनवस्तूनां सञ्चयः, मलिनवस्तुनः सञ्चयः इव, सङ्ग्रहः इव।
द्रविणम् इत्युक्ते धनं। ये धर्माचारं त्यक्तवन्तः तेषां कृते धनम् इत्येतत् मलिनवस्तूनां सञ्चयः इव इत्युक्ते निष्प्रयोजकः इति, प्रयोजनाय न भवति। सन्तः कुर्वन्ति यत्नेन धर्मस्यार्थे धनार्जनं धर्माचारविहीनानां द्रविणं मलसञ्चयः यत्करोत्यरुचिं क्लेशं तृष्णां मोहं प्रजागरं न तद्धनं कदर्याणां हृदयव्याधिरेव तत्। यत् धनं अरुचिं करोति, क्लेशं करोति, तृष्णां करोति, मोहं करोति, प्रजागरं करोति, तादृशं न धनं कदर्याणां तत् धनमेव न। तर्हि किं तत् हृदयव्याधिः इत्युक्ते, हृदयव्याधिः इत्युक्ते तत्र हृदयस्य रोगः इव तत् धनम् इत्युक्ते सर्वदा दुःखं जनयति इति। अतः यत् धनम् अरुचिम् उत्पादयति, अरुचिः इत्युक्ते तत्र अनासक्तिः इत्यपि वक्तुं शक्यते, आहारस्य रुचिमपि नाशयति इत्यपि अत्र स्वीकर्तुं शक्यते। आहारस्य रुचिं नाशयति, अथवा धनस्य व्ययं कर्तुं सः न इच्छति इति कारणेन कुत्रापि तस्य रुचिः न भवति। अतः अरुचिम् उत्पादयति यत् धनं, पुनः यत् धनं क्लेशम् उत्पादयति, यत् धनं तृष्णाम् उत्पादयति। तृष्णा इत्युक्ते पिपासा इत्युक्ते पुनः इतोपि सम्पादनीयम् इत्येताम् इच्छां यत् धनम् उत्पादयति, तथैव मोहम् उत्पादयति, तथैव प्रजागरम् उत्पादयति। प्रजागरः इत्युक्ते निद्राहीनता इत्युक्ते सः निद्रामपि कर्तुं न शक्नोति। इत्युक्ते यत् धनं निद्रामपि नाशयति इत्युक्ते प्रजागरम् उत्पादयति। कदर्याणां तत् धनं, कदर्याणां धनम् एतत् सर्वं करोति, कृपणानां धनम् एतत् सर्वं करोति। अतः तद् वस्तुतः धनमेव न, अपि तु तत् हृदयव्याधिरेव। अतः यत्करोत्यरुचिं क्लेशं तृष्णां मोहं प्रजागरं न तद्धनं कदर्याणां हृदयव्याधिरेव तत्। अनन्तरं वर्धते यो धनव्याधिः सुखभोगविभोगकृत् सुखभोगवियोगकृत् तस्य आशुशमनं पथ्यं राजवैद्यचिकित्सया। यः धनव्याधिः वर्धते, कीदृशः? सुखभोगवियोगकृत्। सुखेन अथवा सुखभोगेन यस्य इत्युक्ते धनेन उत्पन्नः व्याधिः धनव्याधिः। सः धनव्याधिः केन कारणेन भवितुमर्हति इत्युक्ते अतीव सुखभोगेन। अतीव सुखभोगः यदि क्रियते तर्हि धनस्य व्याधिः वर्धते, अथवा धनस्य वियोगेन धनस्य व्याधिः वर्धते। वियोगेन व्याधिवर्धनम् इत्युक्ते धनं नास्ति चेत् इतोपि सम्पादनीयम् इति इच्छा भवति, तेन कारणेन धनस्य व्याधिः वर्धते। यदि अतीव सुखभोगः क्रियते तर्हि तदर्थम् इतोपि धनं अर्जनीयम् इति इच्छा भवति, तेन रूपेण धनस्य व्याधिः वर्धते। एवं सुखभोगवियोगकृत् यः धनव्याधिः इत्युक्ते सुखभोगेन वा वियोगेन वा उत्पन्नः यः धनव्याधिः, यश्च धनव्याधिः वर्धते तस्य आशुशमनं पथ्यं। तादृशस्य धनव्याधेः, अत्र व्याधिः इति पुंलिङ्गे, इकारान्तपुंलिङ्गशब्दः, तादृशस्य धनव्याधेः तस्य आशुशमनं पथ्यम्। आशु इत्युक्ते तत्क्षणं, शीघ्रमेव। तस्य धनव्याधेः आशुशमनं पथ्यं। पथ्यम् इत्युक्ते हितकरम् इति।
इत्युक्ते तस्य धनव्याधेः शीघ्रमेव शमनं कृतं चेत् तत् हितकरम्। राजवैद्यचिकित्सया, अत्र राजवैद्यचिकित्सा इत्युक्ते राजवैद्यस्य चिकित्सा इति एकः अर्थः। इत्युक्ते तत्र राजवैद्यः इत्युक्ते राज्ञः एव वैद्यः आगत्य चिकित्सां करोति इति न। इत्युक्ते कश्चित् अतीव निपुणः अनुभवी परिणतः वैद्यः इत्यर्थः। तादृशस्य वैद्यस्य चिकित्सया तस्य धनव्याधेः आशु शमनं करणीयं, तदेव हितकरं, तदेव पथ्यम् इति। वर्धतेयो धनव्याधिः सुखभोगवियोगकृत् तस्य आशु शमनं पथ्यं राजवैद्यचिकित्सया। लोभ अन्नाभूत् गृहे यस्य कदाचित् कश्चिदुत्सवः नृत्यन्ति पटहैस्तस्य निधने धनभागिनः। यस्य गृहे लोभात् लोभकारणेन कदाचिदपि कश्चिदपि उत्सवः न अभूत्, इत्युक्ते धनव्ययं कर्तुं सः नैच्छति इति कारणेन कदापि सः उत्सवं न कृतवान्, कदापि सः उत्सवं नाचरितवान्, कमपि उत्सवं नाचरितवान्। तादृशस्य निधने सति, तादृशस्य मरणे सति, यदा सः मरणं प्राप्नोति तदा धनभागिनः, इत्युक्ते तस्य धने येषां शेर् अस्ति तादृशाः धनभागिनः इति। इत्युक्ते तस्य धने येषां भागः अस्ति तादृशाः धनभागिनः एतस्य निधने सति पटहैः नृत्यन्ति। पटहः इत्युक्ते वाद्यविशेषः। इत्युक्ते युद्धादिषु उपयोगं कुर्वन्ति खलु पटहाः। भेरी इत्यस्ति, दुन्दुभिः इत्यस्ति, पटहः इति, एते सर्वेपि तत्र ताडनेन, यस्य वाद्यस्य ताडनेन ध्वनिः उत्पाद्यते तादृशानि वाद्यानि एतानि। पटहः इत्यपि तादृशः कश्चन वाद्यः। पटहैः इत्युक्ते पटहानां वादनेन, पटहानां ताडनेन ते नृत्यन्ति, इत्युक्ते अतीव सन्तोषं ते अनुभवन्ति इत्यर्थः। येषां मृतः इति ते सर्वे, इत्युक्ते एतस्य धने ये भागिनः सन्ति ते सर्वेपि एतस्य निधने सति सन्तोषम् आचरन्ति, उत्सवम् आचरन्ति, सन्तुष्टाः भवन्ति, नृत्यन्ति। अतः जीवितावधौ यदि उत्सवं नाचरति लोभात्, लोभकारणेन, तस्य निधने सति अन्ये उत्सवम् आचरन्ति इति। लोभात् नाभूत् गृहे यस्य कदाचित् कश्चिदुत्सवः नृत्यन्ति पटहैस्तस्य निधने धनभागिनः। कणाचामतुषाङ्गारान् यत्नेन परिरक्षसि मूषकापहृतं कोशे रत्नराशिं न पश्यसि। इत्युक्ते ये लोभिनः सन्ति ते अज्ञानवशात् किं किं कुर्वन्ति इति। कणाचामतुषाङ्गारान् यत्नेन परिरक्षसि, त्वं किं करोषि इति चेत् कणं, कणः इत्युक्ते तत्र धान्यकणाः इति स्वीकर्तुं शक्यते। आचामः इत्युक्ते आहारवस्तु, आहारवस्तूनि आचामाः। तथैव तुषः, तुषः इत्युक्ते धान्यानां त्वक्। यदा व्रीहिः भवति, व्रीहेः त्वचं निष्कासयामः चेत् तण्डुलः प्राप्यते। तर्हि तस्य व्रीहेः या त्वक् भवति सा त्वक् एव तुषः इत्युच्यते। आहत्य धान्यानां त्वक् तुषः इत्युक्ते। पुनः अङ्गारः, अङ्गारः इत्युक्ते यदा काष्ठं ज्वलति, ज्वलनानन्तरं सम्पूर्णतया भस्म इतोपि न जातं, ततः पूर्वतनी स्थितिः, इत्युक्ते तत्र इतोपि अग्निः अस्ति किन्तु अग्नेः ज्वाला नास्ति,
स एव अङ्गारः इति। इत्युक्ते अग्नेः तत्र ज्वाला न भवति, किन्तु काष्ठम् इतोपि भस्म अपि न जातम्। काष्ठं दग्धमस्ति, किन्तु अग्निः इतोपि अस्ति। तदेव काष्ठम् अङ्गारः इत्युच्यते। एतेषां सर्वेषामपि यत्नेन परिरक्षणं त्वं करोषि। इत्युक्ते यानि निष्प्रयोजकानि सन्ति, निष्प्रयोजकानां सर्वेषामपि, इत्युक्ते निष्प्रयोजकानि इत्युक्ते यानि अल्पमूल्यानि, येषां तथा महत्त्वं नास्ति, तादृशानां कष्टेन परिरक्षणं भवान् करोति। मूषकापहृतं कोशे रत्नराशिं न पश्यति। कोशे, भवतः कोशे, कोशः इत्युक्ते तत्र भण्डारम् इत्यर्थः। कोशः इत्युक्ते युतकस्य शर्ट् कोशः इत्युक्ते पाकेट् इत्यर्थः न, अपि तु तस्य भाण्डारम्, यत्र धनादीनां सञ्चयः क्रियते, धनादिकं यत्र स्थाप्यते, यत्र स्टोर् क्रियते, तत् कोशः इत्युक्ते। कोशे विद्यमानः रत्नराशिः मूषकेन अपहृतः इत्यपि भवान् न जानाति। इत्युक्ते तात्पर्यं किम् इत्युक्ते तत्र वृथा तत् स्थाप्यते, तस्य उपयोगः न क्रियते। इत्युक्ते अन्ततो गत्वा तस्य एतादृशी एव स्थितिः भवति, किन्तु भवान् तत्र अवधानं न करोति। कष्टेन यानि वस्तूनि अल्पमूल्यानि सन्ति तेषामेव भवान् सङ्ग्रहणं करोति। महोदय, अत्र मम एकः प्रश्नः अस्ति। पूर्वतनश्लोकेषु सर्वत्र तस्य तस्य इति उपयोगः अभवत् खलु? इत्युक्ते प्रथमपुरुष तस्य, अन्य कोऽपि अस्ति, एकः कोऽपि मनुष्यः अस्ति, तस्य उपरि तस्य विवरणम्। अनन्तरम् अत्र 34, 35, 36 श्लोकमध्ये किमर्थं सि आगतम् इत्युक्ते त्वं प्रयोगः किल? इदानीं मध्यमपुरुषप्रयोगः किल? सो प्रथमपुरुषतः मध्यमपुरुष कथं परिवर्तनम् अभवत्? एण्ड् when did that happen, the transition happen? अत्र पञ्चत्रिंशे श्लोके तथा नास्ति। तत्र ति अस्ति। षट्ठे श्लोके अस्ति। सत्यं न, वस्तुतः एतानि सर्वाण्यपि वाक्यानि सा पत्नी पतिमुद्दिश्यैव वदन्ती अस्ति। इदानीम् एतावत्पर्यन्तं 35तमश्लोकपर्यन्तं सा सामान्यरूपेण कृपणाः किं कुर्वन्ति इति सामान्यरूपेण उक्तवती। अतः सर्वमपि प्रथमपुरुषे अस्ति। इदानीं सा विशेषरूपेण भवान् एतादृशं कार्यम् अथवा त्वम् एतादृशं कार्यं करोषि इति वदति। इत्युक्ते विशेषरूपेण एषः यत् करोति कार्यं तद्विषये इदानीम् एतस्मिन् श्लोके वदन्ती अस्ति। पूर्वतनेषु श्लोकेषु एतेन यत् क्रियते तदेव कार्यम् उद्दिश्य इति न, सामान्यरूपेण कृपणाः यत् कुर्वन्ति तत् कार्यम् उद्दिश्य सा उक्तवती। अतः सामान्यरूपेण इन् जनरल् तत् सर्वम् उक्तम्। अतः प्रथमपुरुषे अस्ति। अत्र साक्षात् एतमेव उद्दिश्य वदन्ती अस्ति। एतेन यत् क्रियते तदेव सा वदन्ती अस्ति। अतः मध्यमपुरुषे इति। अन्यः कोऽपि विशेषः अत्र न दृश्यते। अस्तु, अवगतं महोदय, धन्यवादः। धनेन दर्पः को नाम यत्क्षणेन विनश्यति रक्ष्यमाणं व्ययेनैव भक्ष्यमाणम् उपप्लवैः। धनेन दर्पः को नाम यत्क्षणेन विनश्यति। को नाम अयं धनेन दर्पः इत्युक्ते धनकारणेन यः दर्पः जनैः प्रदर्श्यते, कः एषः दर्पः इत्युक्ते किमर्थम् एवं दर्पं दर्शयन्ति। येन धनेन एते दर्पं दर्शयन्ति तत् धनं क्षणेन विनश्यति। इत्युक्ते दीर्घकालं न तिष्ठत्येव, अल्पेनैव कालेन तस्य विनाशः भवति, क्षणेनैव तस्य विनाशः भवति। पुनः रक्ष्यमाणं व्ययेनैव, तस्य रक्षणं करणीयं चेत् व्ययः करणीयः, अन्यथा उपप्लवैः भक्ष्यमाणं तत् धनं भवति। उपप्लवाः इत्युक्ते
अनिरीक्षिताः आपदः, तत्र कदाचित् चौर्यं स्यात् अथवा कदाचित् प्रवाहः स्यात्, कदाचित् यत्किमपि कारणं स्यात्, अथवा कदाचित् अग्निना दग्धं भवेत्। एवं येन केन एते सर्वे उपप्लवाः। एतैः उपप्लवैः धनं भक्ष्यमाणं भवति। इत्युक्ते येन धनेन कश्चित् दर्पम् अनुभवति अथवा दर्पं प्रदर्शयति तत् धनम् उपप्लवैः भक्ष्यमाणम्। पुनः तत् धनं व्ययेनैव रक्ष्यमाणम्। इत्युक्ते तस्य रक्षणं करणीयं चेत् व्ययः करणीयः, अन्यथा तत् उपप्लवैः भक्ष्यते। तादृशेन धनेन किमर्थम् एते दर्पम् अनुभवन्ति, किमर्थम् एते दर्पं कुर्वन्ति? धनेन दर्पः को नाम यत्क्षणेन विनश्यति, रक्ष्यमाणं व्ययेनैव भक्ष्यमाणम् उपप्लवैः, विचार्यमाणस्तत्त्वेन दैवाधीनतया नृणां न कस्याञ्चित् अवस्थायां धनलोभः प्रशस्यते। तत्त्वेन विचार्यमाणः इत्युक्ते तत्त्वेन विचार्यमाणे सति, इत्युक्ते वस्तुतः चिन्तयामः चेत् दैवाधीनतया नृणां दैवाधीनतया विचार्यमाणे सति, इत्युक्ते नराः, अत्र नृणाम् इत्यत्र नृ शब्दः अस्ति, ऋकारान्तः नृ शब्दः, तस्य षष्ठीविभक्तौ बहुवचने नृणाम् इति, ना नरौ नरः इति एवं रूपाणि तस्य भवन्ति। इत्युक्ते मनुष्याः दैवाधीनाः इति कारणेन तत्त्वेन विचार्यमाणे सति धनलोभः केनापि कस्याञ्चिदपि अवस्थायां धनलोभः न प्रशस्यते। केनापि कारणेन धनलोभः न उचितः, न युक्तः, न प्रशस्तः इति। विचार्यमाणस्तत्त्वेन दैवाधीनतया नृणां न कस्याञ्चिदवस्थायां धनलोभः प्रशस्यते। कलौ काले खले मित्रे पुत्रे दुर्व्यसनान्विते, तस्करेषु प्रवृद्धेषु लुब्धे राज्ञि धनेन किम्? इदानीम् इतः आरभ्य एतादृशेन धनेन किं प्रयोजनम्, एतादृशेन धनेन किं प्रयोजनम् इति तत्र एकैकामपि तत्र विविधाः युक्तीः दर्शयति। तत्र आदौ वदति कलौ काले खले मित्रे पुत्रे दुर्व्यसनान्विते। कलौ काले, कलिः कालः, तस्य सप्तमी विभक्तौ कलौ काले इति, इत्युक्ते कलियुगे, इत्युक्ते यस्मिन् युगे सर्वत्र अनाचारः भवति तादृशे कलियुगे खले मित्रे पुत्रे दुर्व्यसनान्विते। खले मित्रे, मित्रं खलम् अस्ति, इत्युक्ते तस्य मित्रं दुष्टं। कलिः कालः कलिकालः, पुनः पुत्रः कीदृशः? दुर्व्यसनान्वितः पुत्रः। पुनः तस्करेषु प्रवृद्धेषु, यत्र तस्कराः प्रवृद्धाः भवन्ति, तस्कराः इत्युक्ते चोराः, यत्र चोराः प्रवृद्धाः भवन्ति, अपि च लुब्धे राज्ञि, राजा यत्र लुब्धः इत्युक्ते लोभी। एतेषु सन्दर्भेषु धनेन किं प्रयोजनम् इति, धनं किमपि कस्मैचित् प्रयोजनाय न भवति। यतोहि कलियुगं, तत्र अनाचारः एव सर्वत्र भवति। अतः सञ्चितेन धनेन सञ्चितं धनं न तिष्ठति। पुनः मित्रं दुष्टम् अस्ति, इत्युक्ते तादृशेन मित्रेण एतस्य धनस्य हरणम् एव क्रियते।
अतः एतस्य समीपे धनं न तिष्ठति। पुनः पुत्रः दुर्व्यसनान्वितः। दुर्व्यसनानि इत्युक्ते मद्यपानम् अथवा द्यूतम् इत्यादीनि दुर्व्यसनानि पुत्रस्य सन्ति। तादृशः पुत्रः पितुः धनं नाशयत्येव। पुनः तस्कराः प्रवृद्धाः। यत्र चोराणां संख्या अधिका अस्ति तत्रापि धनं न तिष्ठति। सङ्गृहीतमपि धनं सञ्चितम् अपि धनम् अपहृतं भवति। अपि च लुब्धे राज्ञी, राजा लुब्धः, राजा लोभी अस्ति इति कारणेन कररूपेण इत्युक्ते टैक्स् रूपेण कररूपेण धनं सः स्वीकरोति, अपहरति। यदि एतादृश्यः परिस्थितयः भवन्ति तर्हि धनेन किं प्रयोजनम् इत्युक्ते सङ्गृहीतमपि धनं न तिष्ठति। अतः कलौ काले खले मित्रे पुत्रे दुर्व्यसनान्विते तस्करेषु प्रवृद्धेषु लुब्धे राज्ञि धनेन किम् ऋणिकैः कलहैर्नित्यम् अच्छिन्नगणनागतेः दानद्विषो नपत्यस्य मन्दाग्नेश्च धनेन किम् यः ऋणिकैः कलहैः नित्यम् अच्छिन्नगणनागतिः। ऋणिकैः कलहैः ऋणकारणेन जायमानाः कलहाः ऋणिकाः कलहाः। ऋणिकः इत्युक्ते ऋणकारणेन जायमानः इति। इत्युक्ते एषः अन्यस्मै ऋणं दत्तवान् अथवा एषः अन्यस्मात् ऋणं स्वीकृतवान् इति तत्र उभयथा अपि तत्र प्रसङ्गः भवितुम् अर्हति। तादृशे सन्दर्भे नित्यम् अच्छिन्नगणनागतेः गणनागतिः इत्युक्ते सः तस्य धनगणना कदापि न छिन्ना भवति। अच्छिन्ना गणनागतिः यस्य सः अच्छिन्नगणनागतिः इत्युक्ते तेन सर्वदापि धनस्य गणना करणीया। तस्य धनगणना कदापि छिन्ना न भवति इत्युक्ते तस्य धनगणना कदापि न समाप्यते। कारणं किम् इत्युक्ते सः कस्मैचित् ऋणं दत्तवान्, तत्सम्बद्धः कलहः प्रचलति, अथवा सः कस्माचित् ऋणं स्वीकृतवान्, तत्सम्बद्धः कलहः प्रचलति। एतेन कारणेन निरन्तरं तेन धनगणना करणीया। तादृशेन धनेन किं प्रयोजनम्? पुनः दानद्विषः अनपत्यस्य। पुनः सः दानद्विट् अस्ति, दानं सः द्वेष्टि। दानद्विषः इति तत्र षष्ठीविभक्तौ एकवचनं। तत्र दानद्विष् इति शब्दः षकारान्तं प्रातिपदिकं, तस्य दानद्विषः इति। दानद्विट्, दानद्विषौ, दानद्विषः। दानद्विषः तस्य, पुनः अनपत्यस्य, सः अनपत्यः, अपत्यरहितः, तस्य पुत्राः तस्य अपत्यानि न सन्ति। तादृशः मन्दाग्निः। मन्दाग्निः इत्युक्ते अग्निः इत्युक्ते अत्र जीर्णरसाः इत्युक्ते यत् भुक्तं तत् तस्य जीर्णं न भवति। भुक्तस्य जीर्णीकरणे तस्य सामर्थ्यं नास्ति। तादृशस्य धनेन किं प्रयोजनम्? एवञ्च ऋणिकैः कलहैः नित्यम् अच्छिन्नगणनागतेः दानद्विषः अनपत्यस्य मन्दाग्नेः च धनेन किं प्रयोजनम्? अनन्तरं सहसा आसादितार्थस्य राजद्रोहादिपातकैः भयादव्ययशीलस्य शल्येनेव धनेन किम्? राजद्रोहादिपातकैः सहसा आसादितार्थस्य, सः
कृपणः चेदपि उत्तममार्गेण यदि धनम् अर्जितवान् तर्हि चिन्ता नास्ति। यदि सः राजद्रोहादिपातकं कृत्वा यदि सहसा धनम् अर्जितवान्, सहसा इत्युक्ते अल्पकालेन, ओवर्नैट् इति वदन्ति खलु, ओवर्नैट् सः धनिकः सञ्जातः, सः तथा धनं सम्पादितवान्, किन्तु कथं? राजद्रोहादिपातकैः। राजद्रोहादिपातकैः इत्युक्ते तत्र बहुभिः प्रकारैः भवितुम् अर्हति। तत्र करम् अदत्वा अथवा येन केनापि प्रकारेण राजद्रोहं कृत्वा यदि सहसा इत्युक्ते शीघ्रम् अल्पकालेन यत् धनं सः आसादितवान्, सम्पादितवान्, किन्तु भयाद् अव्ययशीलः, तथा सम्पादितं धनं व्ययीकर्तुं सः धैर्यं न करोति, तस्य व्ययात् सः बिभेति। इत्युक्ते तादृशस्य धनस्य व्ययं सः करोति चेत् तत्र तद् धनं तस्य समीपे अस्ति इति ज्ञायेत इति कृत्वा सः भयात् धनस्य व्ययं न करोति। अतः भयात् अव्ययशीलस्य, सः व्ययशीलः न, इत्युक्ते व्ययं कर्तुं सः न शक्नोति, न इच्छति च। तादृशस्य शल्येन इव धनेन किं? धनं तस्य कृते शल्यम् इव। शल्यमित्युक्ते तत्र सूची इव विद्यमानं वस्तु। वस्तुतः शल्यमित्युक्ते सूची एव। इत्युक्ते सूची यथा अस्मान् तुदति अथवा सूची यथा अस्मान् विध्यति, अस्मान् पीडयति, तथा तत् धनमपि पीडयति। अतः शल्येन इव विद्यमानेन धनेन किं प्रयोजनम्? शल्यम् इव धनं, तत्र इव इत्यस्य प्रयोगे उपमानोपमेयोः द्वयोरपि समाना विभक्तिः भवेदिति नियमः। अतः शल्यम् इव अस्ति धनम्। इदानीं धनेन किम् इति, धनेन इति तृतीया विभक्तिः प्रयोक्तव्या। अतः धनम् अत्र उपमेयम्, शल्यम् उपमानम्, अतः उपमानवाचकशब्दः अपि तृतीया विभक्तौ प्रयोक्तव्यः। अतः शल्येन इव धनेन किं प्रयोजनम् इत्युक्ते शल्यमिव विद्यमानं तत् धनं, तेन किं प्रयोजनम् इति। अग्रेपि एवमेव उपमानवाचकशब्दस्य तृतीया विभक्तौ प्रयोगः प्राप्येत। तत्र सर्वत्रापि कारणं तदेव, उपमानोपमेयोः समानविभक्तिकत्वं भवेत्। तत्र धनेन इति तृतीया विभक्तिः प्रयुक्ता इति कारणेन उपमानवाचकशब्दाः यत्र यत्र प्रयुज्यन्ते तत्र सर्वत्रापि ते तृतीया विभक्तौ स्युः। घोरप्रतिग्रहग्रामग्रस्तोदग्रगुणौजसः तद्विभागानभिज्ञस्य धूर्ताप्तस्य धनेन किम्? अत्र एकं दीर्घं समस्तपदं प्रयुक्तम्। अयं श्लोकः कस्मिंश्चित् पाठे अयं श्लोकः नास्ति इति अत्र अधः अस्ति। घोरप्रतिग्रहग्रामग्रस्त उदग्रगुणौजसः, तत्र एकैकस्य शब्दस्य अर्थः तु वक्तुं शक्यते, तत्र समस्तपदस्य तात्पर्यं किम् इति किञ्चित् चिन्तनीयं स्यात्। प्रतिग्रहः इत्युक्ते धनस्य प्राप्तिः, धनस्य स्वीकरणम् इत्यर्थः। घोरशब्दस्य अर्थं तु वयं जानीमः। ग्रामशब्दस्य वयं प्रसिद्धार्थे प्रयोगं कुर्मः, ग्रामः इति जानीमः। ग्रामः इति शब्दस्य समूहः इत्यपि अर्थः अस्ति। ग्रस्तः इत्युक्ते तेन गृहीतः। उदग्रगुणौजसः, उदग्रः इति शब्दस्य मुख्यः, प्रधानः इत्यर्थः अस्ति। गुणेन यस्य ओजः उत्पन्नं सः गुणौजाः, तस्य गुणौजसः।
इति एवं रीत्या तत्र एतानि पदानि सन्ति। इदानीम् एतेषां पदानाम् अत्र कस्मिन् अर्थे समासः कृतः इति तत्र चिन्तनीयम्। इत्युक्ते सः बहुभिः प्रकारैः धनं सम्पादितवान् इति एतेन शब्देन ज्ञायते। बहुभिः प्रकारैः सः प्रतिग्रहः इत्युक्ते धनस्य स्वीकरणम् इत्युक्ते बहुभिः प्रकारैः धनं सः सम्पादितवान् प्राप्तवान्, किन्तु तद्विभागानभिज्ञस्य तस्य धनस्य विभागं कर्तुं न जानाति सः। तस्य धनस्य विभागे सः अनभिज्ञः। एवं रीत्या धूर्ताप्तस्य धूर्तेन आप्तः यः धनं धूर्ताप्तः इत्युक्ते धूर्तेन आप्तः इति, अथवा धूर्तः आप्तः यस्य सः इत्यपि तत्र विग्रहवाक्यं वक्तुं शक्यते। इत्युक्ते यस्य आप्तः धूर्तः अस्ति तादृशस्य, अथवा दुष्टेन प्रकारेण आप्तं धनं यः धूर्ततया धनम् आप्तवान् सः धूर्ताप्तः इत्यपि अत्र वक्तुं शक्यते। सन्दर्भानुसारं तथा अर्थः अत्र कल्पनीयः भवति। इत्युक्ते सः बहुभिः प्रकारैः धनं सम्पादितवान्, किन्तु तस्य विभागः कथं करणीयः, तस्य विनियोगः कथं करणीयः इति न जानाति। तादृशस्य धनेन किं प्रयोजनम् इति। तत्र समस्तपदस्य अर्थः तु चिन्तनीयः। अहं स्पष्टरूपेण किमपि तत्र वक्तुं न शक्नोमि। पश्यामः, कदाचित् ज्ञातं चेत् वदिष्यामि अनन्तरं रात्रिसेवावसन्नस्य शीतवातातपस्थितेः प्रभुदृष्टिप्रहृष्टस्य कष्टार्हस्य धनेन किम्। इदानीं कश्चित् धनम् अर्जयितुं बहूनि कष्टानि अनुभवति। रात्रिसेवावसन्नस्य, रात्रिसेवया यः अवसीदति सः रात्रिसेवावसन्नः। अवसन्नः इत्युक्ते यः अवसीदति सः अवसन्नः। तत्र सीदति इत्यस्य कृतप्रत्ययान्तरूपं सन्नः इति। अवसीदति इत्युक्ते यः पीडाम् अनुभवति अथवा कष्टम् अनुभवति, कष्टमनुभूतवान्, तादृशः। केन? रात्रिसेवया। रात्रिसेवां कृत्वा इत्युक्ते रात्रिसेवा इत्यस्य नैट् ड्यूटी इति अर्थः अत्र। तथा कृत्वा यस्य अतीव कष्टं सञ्जातम् इत्युक्ते तस्य स्वास्थ्यं नष्टम् इति वा किमपि, शीतवातातपस्थितेः यस्य स्थितिः शीते भवति, शीते सः तिष्ठति अथवा वाते तिष्ठति अथवा आतपे तिष्ठति, इत्युक्ते तथा स्थित्वा तेन कार्यं करणीयम्। एवं विविधैः कष्टैः विविधानि कष्टानि अनुभूय सः धनं सम्पादितवान्। प्रभुदृष्टिप्रहृष्टस्य, एतावत् सर्वं कृत्वा प्रभुदृष्ट्या प्रहृष्टः इत्युक्ते यदि स्वामी प्रभुः प्रसन्नः भवति तर्हि एषः सन्तुष्टः। इत्युक्ते एतस्य सन्तोषः यदि भवेत् तर्हि एतस्य स्वामी एतस्य विषये सन्तुष्टः भवेत्, प्रसन्नः भवेत्। इत्युक्ते एतेन सर्वदापि एतस्य स्वामी सन्तोषणीयः। एवं रीत्या कष्टम् अनुभूय यत् धनं सम्पादितं तादृशेन धनेन किं प्रयोजनं। कष्टार्हस्य, यः कष्टम् अर्हति, यः कष्टम् अर्हति इत्युक्ते यः कष्टेन एवं धनं सम्पादितवान् तस्य धनेन किं प्रयोजनम्। रात्रिसेवावसन्नस्य शीतवातातपस्थितेः प्रभुदृष्टिप्रहृष्टस्य कष्टार्हस्य धनेन किम्। अनन्तरं प्रभूतलाभलोभेन प्रयुक्तार्थस्य सर्वतः भूर्जदृष्टेन तुष्टस्य नष्टबुद्धेर्धनेन किम्।
इदानीम् एषः अन्यविधः इत्युक्ते केन केन प्रकारेण धनं सम्पादितम् इति अत्र वदति। एवं रीत्या धनं सम्पाद्यापि किं प्रयोजनं प्राप्नुमः, एवं रीत्या धनं सम्पाद्यापि एतादृशेन धनेन किं प्रयोजनं प्राप्नुमः इति। अत्र तु बहवः विषयाः इदानीम् अस्माकं विषयेपि अन्विताः भवन्ति। यथा कश्चित् तत्र पूर्वमुक्तं खलु, धनं तेन सम्पादितं तत्र 39 श्लोके यदुक्तं धनं तेन सम्पादितमस्ति, किन्तु कालः समीचीनः नास्ति, पुनः अयोग्यानि मित्राणि तस्य सन्ति, एतस्य धनं सर्वमपि ते नाशयन्ति, पुनः पुत्रः व्यसनी अस्ति, दुर्व्यसनेन ग्रस्तः अस्ति, पुनः तत्र तस्कराः सन्ति, राजा अपि लुब्धः अस्ति, तादृश्यां स्थितौ धनमस्ति चेदपि किं प्रयोजनम् इति आदौ उक्तं। द्वितीयः सन्दर्भः, सः ऋणं ददाति अथवा ऋणं स्वीकरोति, तेन कारणेन सर्वदापि कलहः तेन क्रियते अन्यैः सह, सः दानं कर्तुं न इच्छति, तस्य पुत्राः न सन्ति, यत् भुक्तवान् सः तत् जीर्णं न भवति, तादृश्यां स्थितौ सः अस्ति, तादृशस्य धनेन किं प्रयोजनं। पुनः यदि अन्यः कश्चित् अन्यायमार्गेण इत्युक्ते राजद्रोहादिकं कृत्वा, इत्युक्ते लॉ इत्यस्य तत्र ये तत्र धर्मनियमाः सन्ति अथवा नीतिसंहिताः याः सन्ति तासाम् उल्लङ्घनं कृत्वा इत्युक्ते अनलॉफुल यत्किमपि कार्यं कृत्वा सः धनं सम्पादितवान्, तादृशेन धनेन किं प्रयोजनं, किमर्थम् इत्युक्ते तत् धनं सः व्ययीकर्तुं न शक्नोति। इत्युक्ते एतत् सर्वं वयम् इदानीमपि पश्यामः, इदानीमपि जनाः यत् कुर्वन्ति तादृशमेव अस्ति। इत्युक्ते एवं सम्पादितेन धनेन किमपि प्रयोजनं नास्ति इति। पुनः धनं महता कष्टेन सम्पादितं, तस्य व्ययः कथं करणीयः इति कश्चित् न जानाति, तस्यापि धनेन किमपि प्रयोजनं नास्ति। पुनः अपरः कश्चित् महता कष्टेन धनं सम्पादितवान्, सः कष्टेन धनं सम्पादितवान् किन्तु तस्य अनुभवं प्राप्तुं सः न शक्नोति, पुनः धनं सम्पादयितुं तेन यानि कष्टानि अनुभूतानि तेन तस्य स्थितिः अतीव शोचनीया सञ्जाता, तस्य स्वास्थ्यं नष्टं, तस्य इत्युक्ते सः सन्तोषेण जीवितुं न शक्नोति, तादृशस्य धनेन प्रयोजनं किम् इत्यादिकं सर्वम् उच्यते। इदानीम् अन्यविधां परिस्थितिं वदति, प्रभूतलाभलोभेन प्रयुक्तार्थस्य सर्वतः, प्रभूतलाभलोभेन कुत्रचित् अर्थः प्रयुक्तः, अत्र अर्थः प्रयुक्तः इत्युक्ते इन्वेस्ट् कृतम् इति अर्थः। इत्युक्ते महान् लाभः प्राप्यते इति बुद्ध्या धनं कश्चित् कुत्रचित् प्रयुङ्क्ते, इत्युक्ते इन्वेस्ट् करोति, इत्युक्ते तत् धनं सः स्वयम् अनुभोक्तुं न शक्नोति। इदानीं यस्मिन् कार्ये अहं धनम् इन्वेस्ट् कृतवान् तेन महान्तं लाभं प्राप्स्यामि इति सः आशया कृतवान् अस्ति। इदानीं तेन भूर्जदृष्टेन तुष्टस्य नष्टबुद्धेः तस्य, सः भूर्जस्य दृष्टेन, दृष्टम् इत्युक्ते तत्र दर्शनम् इत्यर्थः, भावार्थे क्तप्रत्ययः अत्र, दृष्टम् इत्युक्ते दर्शनम् इति, अतः भूर्जदृष्टेन इत्युक्ते भूर्जस्य दर्शनेन। भूर्जम् इत्युक्ते इदानीं वयं डॉक्युमेंट्स् इति यद् वदामः तत् प्राचीनकाले भूर्जपत्रे लिख्यते स्म, तेन अतः तत्र भूर्जपत्रम् इति। इत्युक्ते एतस्य धनसम्बद्धः व्यवहारः यस्मिन् भूर्जपत्रे लिखितः
इत्युक्ते तत्सम्बद्धं डॉक्युमेंट यदस्ति तस्य दर्शनेनैव सः सन्तोषम् अनुभवति। इत्युक्ते तस्य धनं सर्वमपि केवलं तस्य डॉक्युमेंट मध्ये अस्ति, अनुभोक्तुं तस्य समीपे किमपि नास्ति। तादृशेन धनेन किं प्रयोजनम्? अनन्तरं मलशीलस्य वणिजः थूत्कृतस्य जुगुप्सया लशुनस्याशुचेः पाकगन्धेनेव धनेन किम्? इदानीं कश्चित् वणिक् अस्ति, इत्युक्ते वर्तकः कश्चिदस्ति, सः मलशीलः। मलशीलः इत्युक्ते असमीचीनेन मार्गेण, इत्युक्ते वञ्चनां कृत्वा सः वाणिज्यं करोति इति तात्पर्यं स्वीकरणीयमत्र। पुनः जुगुप्सया थूत् कृतः इत्युक्ते सर्वेपि तस्य उपरि थूत् कुर्वन्ति। थूत्कारः इत्युक्ते तत्र स्पिट् इति वदन्ति खलु आङ्ग्लभाषायां, तथा। इत्युक्ते जुगुप्सया, तस्य व्यवहारेण जुगुप्सया जनाः तस्य निन्दां कुर्वन्ति। तादृशः कश्चन वणिक् अस्ति, तस्य धनेन किं प्रयोजनं? कीदृशं तस्य धनम् इत्युक्ते अशुचेः लशुनस्य पाकगन्धेन इव विद्यमानेन धनेन। क्षेमेन्द्रः प्रायः लशुनं न इच्छति इति मन्ये। लशुनः इत्युक्ते गार्लिक्, अतः अशुचिः इति वदति सः। अशुचेः लशुनस्य इत्युक्ते लशुनः अशुचिः इति। इत्युक्ते तामसप्रवृत्तिं जनयति, तत् शुद्धः, सः शुद्धः आहारः न इति। तस्य पाकगन्धेन इत्युक्ते पक्वः यः लशुनः अस्ति तस्य कश्चन गन्धः भवति खलु, तदेव तं गन्धं प्रायः क्षेमेन्द्रः न इच्छति, अतः धनं तादृशम् इति तेन सह धनस्य तुलनां कुर्वन् अस्ति। तेन धनेन किं प्रयोजनम् इति। मलशीलस्य वणिजः थूत्कृतस्य जुगुप्सया लशुनस्याशुचेः पाकगन्धेनेव धनेन किम्? काङ्क्षितेनाप्यलब्धेन भोगार्हेण वयौवने जराजीर्णशरीरस्य भारेणेव धनेन किम्? भोगार्हे नवयौवने, नवयौवनम् इत्युक्ते इदमिदानीं सः युवकः सञ्जातः, इत्युक्ते इदानीं तस्य यौवनमस्ति, तारुण्यमस्ति, भोगम् अर्हति सः। इत्युक्ते इदानीं तस्य धनस्य उपभोगः करणीयः, सुखम् इदानीं तेन वस्तुतः अनुभोक्तव्यम्। तादृशे सन्दर्भे काङ्क्षितेनापि अलब्धेन सः धनं काङ्क्षति, किन्तु तेन धनं न प्राप्यते। अन्ततो गत्वा सः जराजीर्णशरीरः सञ्जातः। तादृशस्य धनं केवलं भारभूतं, धनं तस्य कृते केवलं भारः, अतः भारेणेव धनेन किम्? अत्र भारेण इति धनं भारः, अतः तादृशेन भारेण धनेन किम् इति। इत्युक्ते धनं भारः कदा भवति इत्युक्ते धनस्य उपभोगं सः कर्तुं न शक्नोति चेत्। तादृशस्य इत्युक्ते धनं यस्मिन् समये उपभोगः करणीयः तस्मिन् समये धनम् इष्टवान्, धनं सः काङ्क्षितवान्, किन्तु धनं तेन न प्राप्तम्। इदानीं सः जराजीर्णशरीरः अस्ति, किन्तु इदानीं धनं प्राप्तं, तत् धनं केवलं भारभूतं, तेन धनेन किं प्रयोजनम्? काङ्क्षितेनाप्यलब्धेन भोगार्हेण वयौवने जराजीर्णशरीरस्य भारेणेव धनेन किम्? प्रव्रज्यात्यक्तगेहस्य जनगौरवपूजया धनसङ्घटितार्थस्य बन्धेनेव धनेन किम्?
प्रव्रज्यात् त्यक्तगेहस्य कश्चित् प्रव्रज्य इत्युक्ते सन्यासस्वीकारः। प्रव्रज्यां कृत्वा इत्युक्ते सन्यासं स्वीकृत्य गेहं त्यक्तवान्, गृहं त्यक्तवान्, जनगौरवपूजया जनानां गौरवं पूजां च प्राप्तवान्, धनसङ्घटितार्थस्य तत्र धनशब्दोऽपि प्रयुक्तः अर्थशब्दोऽपि प्रयुक्तः। इत्युक्ते तेन पूर्वं धनसङ्घटनं कृतम्, इत्युक्ते धनसञ्चयः तेन कृतः पूर्वं। तत् धनम् इदानीं तस्य कृते केवलं बन्धनं। सः वस्तुतः सन्यासं स्वीकृत्य इदानीं गृहत्यागं करोति, किन्तु तेन पूर्वं धनं सञ्चितमासीत्। इदानीं तेन धनेन तस्य किमपि प्रयोजनं नास्ति। तत् धनमपि तस्य कृते बन्धः भवति, इत्युक्ते बन्धनं भवति। तेन धनेन तस्य किं प्रयोजनम् इत्युक्ते यत्र यत्र धनं निष्प्रयोजकं भवितुमर्हति तादृशानि स्थलानि अत्र उच्यन्ते इदानीम्। अग्रे शिशोरङ्कुशशून्यस्य पतितस्यापथे विटैः क्षणक्षयोपयोगेन स्वप्नेनेव धनेन किम्। शिशोः अंकुशशून्यस्य अपथे पातितस्य विटैः अपथे पातितस्य कश्चित् शिशुः अस्ति, सः अंकुशशून्यः। अंकुशः इत्युक्ते तत्र गजस्य नियन्त्रणार्थं यस्य वस्तुनः उपयोगः क्रियते तद् वस्तु अंकुशः इति। इत्युक्ते अत्र अंकुशशून्यः शिशुः इत्युक्ते नियन्त्रणरहितः शिशुः, इत्युक्ते यस्य शिशोः नियन्त्रणं न कृतं तादृशस्य शिशोः। पुनः सः शिशुः विटैः, विटाः इत्युक्ते जाराः, विटैः अपथे पातितस्य। अपथे पातितः इत्युक्ते तत्र अपथम् इति एतत् नपुंसकलिङ्गपदम्। अपथम् इत्युक्ते अप्रशस्तः पन्थाः। तत्र अपथम् इत्यस्य विग्रहवाक्यं वक्तव्यं चेत् अप्रशस्तः पन्थाः इति वक्तव्यम्। यदा समासः क्रियते तदा वस्तुतः पथिन् शब्दः नकारान्तः, सः अकारान्तः भवति। पुनः पथिन् शब्दः पुंलिङ्गः, किन्तु इदानीम् अस्मिन् समासे नपुंसकलिङ्गः भवति, अतः अपथम् इति। समस्तपदम् अकारान्तं नपुंसकलिङ्गं, किन्तु विग्रहवाक्यं वक्तव्यं चेत् अप्रशस्तः पन्थाः इति वक्तव्यम्। इत्युक्ते अप्रशस्ते मार्गे विटैः सः शिशुः पातितः। इत्युक्ते विटाः तम् अप्रशस्तं मार्गं प्रति आनयन्ति। क्षणक्षयोपयोगेन स्वप्नेनेव धनेन किम्। उपयोगेन क्षणे एव यस्य धनस्य क्षयः भवति। इत्युक्ते एषः अप्रशस्तं मार्गम् आश्रितवान् इति कारणेन अत्यल्पकाले किञ्चित् उपयोगेनैव तत् धनं सम्पूर्णतया व्ययितं भवति। तादृशेन धनेन स्वप्नेन इव विद्यमानेन धनेन, स्वप्नेन इति किमर्थम् उच्यते इत्युक्ते स्वप्नः तु किञ्चित् कालं यावत् भवति, दीर्घकालं यावत् न तिष्ठति। इत्युक्ते अतीव मधुरः स्वप्नः चेदपि दीर्घकालं यावत् न भवति। तत् वदन्ति खलु स्वप्नः केवलं
कांश्चन निमेषान् एव भवति इति। वयं कदाचित् तत् किञ्चित् दीर्घकालिकम् इति वयम् अनुभवामः, किन्तु वस्तुतः अत्यल्पकाले भवति सः स्वप्नः इति। अतः अत्यल्पकाले एव स्वप्नः नश्यति च। एवं रीत्या स्वप्नः इव विद्यमानेन धनेन किं प्रयोजनम्? अत्रापि तथैव स्वप्नः इव धनम्। अत्र धनेन इत्यस्य उपमानम् इति कारणेन इव इत्यस्य प्रयोगोऽपि कृतः। अतः स्वप्नेन इव धनेन किं प्रयोजनम्? अस्तु, अत्र समापयामि। कोऽपि प्रश्नः अस्ति चेत् पृच्छन्तु कृपया। कोऽपि प्रश्नः अस्ति वा? विजया भगिनी। महोदय अस्ति, तत्र अपथम् इत्यस्य स्थाने अपन्ताः अपि वक्तुं शक्नुमः खलु? अपन्ताः, न पन्ताः, अपन्ताः। न न न, तत्र एतत् अकारान्त नपुंसकलिङ्गमेव भवति एतत् पदम्। तत्र सूत्रं, पाणिनीयं सूत्रं तदेव अस्ति, अपथं नपुंसकम् इति। अतः तत्र अपन्थाः इति न भवति। शोभनः पन्थाः इत्यस्मिन् अर्थे सुपन्थाः इति वक्तुं शक्यते। शोभनः पन्थाः इत्यस्मिन् अर्थे सुपन्थाः इति वक्तुं शक्यते, किन्तु अप्रशस्तः पन्थाः इत्यस्मिन् अर्थे अपथम् इति वक्तव्यम्। वस्तुतः पथिन् शब्दः यदा समासान्ते भवति तदा अकारान्तमेव भवति सर्वत्र, किन्तु सु इति अव्ययेन सह शोभनः इत्यस्मिन् अर्थे सु इति अव्ययेन सह अथवा शोभनम् इत्यस्मिन् अर्थे अन्यत् किमपि अव्ययं प्रयुज्यते चेत् तदानीं केवलं पन्थाः इति तथैव भवति। अन्यथा सर्वत्रापि इदानीं महांश्च असौ पन्थाश्च इत्यर्थेपि महापथः इति वक्तव्यम्। इत्युक्ते सर्वत्रापि एषः शब्दः अकारान्तः भवति समासे। केवलं पथिन् शब्दस्य प्रयोगे पन्थाः, पन्थानौ, पन्थानः इति। यदा नञ् इत्यनेन सह समासः क्रियते तदा केवलम् अकारान्तं भवति इति न, अपि तु नपुंसकलिङ्गमपि भवति। अस्तु महोदय, अवगतम्। इत्युक्ते तत्र शोभनः पन्थाः इत्यत्र सुपन्थाः इति, महांश्च असौ पन्थाः च इत्यत्र महापथः इति। इत्युक्ते शोभनः पन्थाः इत्यत्र सुपन्थाः इत्यत्र प्रातिपदिकं सुपथिन् इति। इत्युक्ते नकारान्तशब्दः समस्तपदं नकारान्तं पुंलिङ्गञ्च। महांश्च असौ पन्थाश्च इत्यत्र महापथः इति भवति। अत्र प्रातिपदिकम् अकारान्तं पुंलिङ्गञ्च। अप्रशस्तः पन्थाः इत्यत्र अपथम् इति समस्तपदम्। अत्र प्रातिपदिकम् अकारान्तं किन्तु नपुंसकलिङ्गम् इति पथिन् शब्दस्य तथा। महोदय अत्र 45 श्लोके तत्र जुगुप्सा इत्युक्ते किमर्थम्? जुगुप्सा इत्युक्ते
किं वक्तव्यं, डिस्गस्टिङ्ग् इत्यर्थः। जुगुप्स इत्युक्ते तत्र कारणं किम् इत्युक्ते तस्य दुष्टव्यवहारेण, इत्युक्ते तादृशस्य वणिजः विषये अत्र उच्यते, सर्वेषां विषये न उच्यते। यः वणिक्, यः वर्तकः वञ्चनां कृत्वा धनं सम्पादयति, तत्र वाणिज्ये सः वञ्चनां करोति, सः ग्राहकैः निन्दितः भवति। तत्र ग्राहकाः तस्य विषये जुगुप्सां प्रकटयन्ति इति तात्पर्यं तत्र। जुगुप्साम् इत्युक्ते कोपः प्रकटीकरोति एवं वा? न, जुगुप्सा इत्युक्ते तत्र अन्यत् किं संस्कृतपदं, घृणा इत्यस्ति। अस्तु अस्तु, धन्यवादः। महोदय, एकः प्रश्नः अस्ति, बेसिक् क्वेश्चन्, क्षम्यताम्। विग्रहवाक्यम् इत्युक्ते किञ्चित् ज्ञातं, परन्तु भवान् किञ्चित् एक्स्प्लेन् करोति वा? कस्य विग्रहवाक्यम् इत्यस्य वा? आम्। विग्रहवाक्यम् इत्युक्ते तत्र समस्तपदम् इत्युक्ते द्वयोः पदयोः योजनेन यत् पदम् उत्पद्यते तत् समस्तपदम्। समासम् अप्लै कृत्वा यत् पदम् आगच्छति तत् पदं वा? न, इदानीं समासः इत्युक्ते किं, वस्तुतः द्वयोः पदयोः योजनम्। द्वयोः पदयोः योजनं कृत्वा यत् एकं पदं निर्मीयते तत् समस्तपदं भवति। यदि समस्तपदे विद्यमानानि पदानि पृथक् पृथक् यदि प्रयोक्तव्यानि तदानीं तत् वाक्यं भवति। तद् वाक्यमेव विग्रहवाक्यम् इति। भवती वेदान्तस्य तृतीयभागे एतत् ज्ञास्यति। अस्तु महोदय, धन्यवादः। प्रत्येकपदं विग्रहवाक्ये कोऽपि एकपदं किमपि एकपदं विग्रहवाक्यम् अनुसरति इति वक्तुं शक्नुमः वा? न, भवती इदानीं समासविषये विग्रहवाक्यविषये चिन्तामेव मा करोतु। भवती यदा वेदान्तस्य तृतीयभागं पठिष्यति तदानीं ज्ञास्यति। महोदय, धन्यवादः। यतोहि एतद् वक्तव्यं चेदपि मया विस्तरेण वक्तव्यं भवति। अस्तु, धन्यवादः। महोदय, अत्र 40 तमे श्लोके दानद्विषो इति लिखितमस्ति, तत्र दानद्विषो इत्युक्ते किमर्थम्? दानद्विट् इति तत्र शब्दः, इत्युक्ते यः दानं द्वेष्टि, दानं द्वेष्टि इत्युक्ते दानस्य विषये यः इत्युक्ते दानं कर्तुं यः न इच्छति सः। न इच्छति। दानस्य द्वेषं करोति इत्यस्य अर्थः कः? दानं कर्तुं न इच्छति इति। द्वेषशब्द, तत्र मूलशब्द द्वेष एव वा? अत्र तु दानद्विष् इति शब्दः प्रातिपदिकम्, इत्युक्ते द्वेषः इत्यत्र यः धातुः अस्ति स एव धातुः अत्रापि। एतत्तु दानद्विष् इति प्रातिपदिकं षकारान्तं भवति, मूर्धन्यषकारान्तं। पुनः प्रथमविभक्तौ एकवचने दानद्विट् इति भवति। दानद्विट्, दानद्विषौ, दानद्विषः, तस्य दानद्विषः। तद्धितं भवति किल? तद्धितं न, समस्तपदमेतत्। अस्तु, धन्यवादः।
इव प्रयोगे उपमान उपमेयोः समानविभक्तिः इति केवलं वा अथवा प्रथमविभक्तौ भवेत् इति विभक्तिः समाना भवेत् इति। सा विभक्तिः या कापि भवितुमर्हति। यथा अत्र इदानीं एतेषु श्लोकेषु तृतीया विभक्तिः प्रयुक्ता, विभक्तिः या कापि भवितुमर्हति, किन्तु समाना भवेदिति नियमः। अस्तु। अन्यत् किमपि? अस्तु, तर्हि अत्र समापयामः। शान्तिमन्त्रं वदामि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। धन्यवादः महोदय। धन्यवादः। धन्यवादः महोदय। धन्यवादः महोदय। शुभरात्रि। शुभरात्रि।